एकादशाधिकशततमः सर्गः। एतावदेतदाख्यानं सोत्तरं ब्रह्मपूजितं रामायणमिति ख्यातं मुख्यं वाल्मीकिना कृतं। ततः प्रतिष्ठितो विष्णुः स्वर्गलोके यथा पुरा येन व्याप्तमिदं सर्वं त्रैलोक्यं सचराचरम्। ततो देवा सगन्धर्वाः सिद्धाश्च परमर्षयः नित्यं शृण्वन्ति संहृष्टाः काव्यं रामायणं दिवि। इदमाख्यानमायुष्यं सौभाग्यं पापनाशनम् रामायणं वेदसमं श्राद्धेषु श्रावयेद्बुधः। अपुत्रो लभते पुत्र मधनो लभते धनं सर्वपापै प्रमुच्येत पादमप्यस्य यः पठेत्। पापान्यपि च यः कुर्यात् अहन्यहनी मानवः। पठत्येकमपि श्लोकं पापात् सपरिमुच्यते। वाचकाय च दातव्यं वस्त्रं धेनु हिरण्यकं वाचके परितुष्टेतु तुष्टास्यु सर्वदेवताः। एतदाख्यानमायुष्यं पठन् रामायणं नरः। सपुत्रपौत्रो लोकेऽस्मिन् प्रीत्यच्चेह महीयते रामायणं। गोविसर्गे मध्याह्ने वा समाहितः सायाह्ने पापराह्णे च वाचयन्नावसीदति। अयोध्यापि पुरी रम्या शून्यावर्षगणान् बहून् वृषभं प्राप्य राजानं निवासमुपयास्यति। एतदाख्यानमायुष्यं सभविष्यं सहोत्तरं कृतवान् प्रचेतसपुत्रस्तद्ब्रह्माप्यन्वमन्यत। अश्वमेधसहस्रस्य वाजपेयायुतस्य च लभते श्रवणादेव सर्गस्यैकस्य मानवः। प्रयागादीनि तीर्थाणि गङ्गाद्या सरितस्तथा नैमिषादीन्यरण्याणि कुरुक्षेत्रादिकाण्यपि गतानि तेन लोकेऽस्मिन् येन रामायणं श्रुतं। हेमभारं कुरुक्षेत्रे ग्रस्ते भाणो प्रयच्छति। यश्च रामायणं लोके शृणोति सदृशा उभौ सम्यक् श्रद्धासमायुक्तः शृणोते राघवीं कथाम्। सर्वपापात् प्रमुच्येत विष्णुलोकं स गच्छति। आदिकाव्यमिदं त्वार्षं पुरा वाल्मीकिना कृतं। यशृणोति तदा भक्त्या स गच्छेत् वैष्णवीं तनुं। पुत्रदाराश्च वर्धन्ते सम्पदः सन्ततिस्तथा। सत्यमेतत् विदित्वा तु श्रोतव्यं नियतात्मभिः। गायत्र्याश्च स्वरूपं तत् रामायणमनुत्तमं। यः पठेत् शृणुयान्नित्यं चरितं राघवस्य भक्त्या निष्कल्मषो भूत्वा दीर्घमायुरवाप्नुयात्। चिन्तयेत् राघवं नित्यं श्रेयप्राप् तुं य इच्छति। श्रावयेदिदमाख्यानं ब्राह्मणेभ्यो दिने दिने। यस्मिदं रघुनाथस्य चरितं सकलं पठेत्
सो सुक्षये विष्णुलोकं गच्छत्येव न संशयः पिता पितामहस्तस्य तथैव प्रतीतामह तत्पिता तत्पिता चैव विष्णुं यान्ति न संशयः चतुर्वर्गप्रदं नित्यं चरितं राघवस्य तु तस्मात् यत्नवता नित्यं श्रोतव्यं परमं सदा शृण्वन् रामायणं भक्त्या यत्पादं पदमेव वा स याति ब्रह्मणस्थानं ब्रह्मणा पूज्यते सदा एवमेतत् पुरावृत्तमाख्याणं भद्रमस्तु वः प्रव्याहरत् विश्रब्धं बलं विष्णो प्रवर्धताम् इत्यर्षे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये उत्तरकाण्डे एकादशाधिकशततमः सर्गः उत्तरकाण्डं सम्पूर्णम् श्रीमद् वाल्मीकि रामायणं सम्पूर्णम्।